नमो नमः। ई पाठशालायां भवतां समेषां छात्राणां हार्दिकं स्वागतम्। अयो छात्राः, ज्योतिषगणितविषये द्वितीये पत्रे सिद्धान्तश्रोमणेः गोलाध्याये दशम पाठे भवतां स्वागतम्। दशम पाठः वर्तते ज्योत्पत्तिः। सर्वेषु सिद्धान्तग्रन्थेषु ज्योत्पत्तिः सर्वैः आचार्यैः प्रतिपादितः, अतः द्योत्पत्ति विषयः अत्यधिकः महत्वपूर्णः वर्तते। अस्य पाठस्य कानिचन उद्देश्यानि सन्ति। क्या साधने नैपुण्यं प्राप्स्यति। अस्य पाठस्य अध्ययनेन ग्रहगणितप्रकरणे सर्वसाधनोपयोगी तज्ज्ञानं स्फुटं भविष्यति। उद्यज्ञानं कर्तुं समर्था भविष्यति। तदनन्तरं च वजज्ञावशा पूज्या ज्ञानं कर्तुं निपुणः भविष्यति। उत्क्रमज्ञादीनां ज्ञानं कर्तुं समर्था भविष्यति। तदनन्तरं च वजज्ञा क्रमज्ञा उत्क्रमज्ञादीनां परिचयात्मकं प्रायोगिक ज्ञानाय उपयोगी भविष्यति। अयो छात्राः, अस्य पाठस्य परिचयः भवतां समक्षम् उपस्थाप्यते। ज्योतिषशास्त्रं कालगणनां करोति। इयं कालगणना ग्रहाणां गतिस्थित्याधारिता भवति। अस्मिन् ब्रह्माण्डगोले ग्रहाः स्वभ्रमणवृत्ते भ्रमन्ताः भूमौ स्वप्रभावेण वैविध्यं जनयन्ति। तत्प्रभावेण च समेऽपि वयं प्रभाविता भवामः। एतेषां ग्रहाणां ग्रहस्थितिज्ञानाय गणितीये युक्तिं चक्रु दैवज्ञा तत्र वृत्तीये गणितम् आधारत्वेन वरिवर्ति। तत्र वृत्तस्य चापान्तर्गतायं च उच्यते। ज्ञानार्थात् चापस्य एक प्रान्तात् केन्द्रगामिनी रेखा द्वितीये प्रान्तात् केन्द्रगामिनी रेखो परिलम्बा तस्य चापस्य ज्ञा उच्यते। ज्ञानं विना बृहत् वृत्तगणितीये ज्ञानं दुष्करं स्यात्। ज्ञानं विना ग्रहाणां सर्वं कर्म निष्फलं भवति। तत्र गोलकल्पनाद्वारा वृत्तेज्ञा क्रमज्ञा उत्क्रमज्ञा कोज्ञा इत्यादयः ज्ञायाः एक प्रकाराः सन्ति। अत्र अस्मिन् पाठे तावत् ज्ञायाः उत्पत्तिं प्रदर्शयामि। गोलज्ञानाय ज्ञानं पटज्ञानाय तर्कज्ञानम् एव आवश्यकं परिवर्ति। तच्च भास्करो विनक्ति अद्ये यथा तन्तुभिः ऊर्ध्वत्रयगरूपैर्निबद्धोऽत्र तथैव गोला दोः कोटिजीवाभिः। अमुं प्रवक्तुं ज्योत्पत्तिमेव प्रथमं प्रवक्षे। अर्थात् अस्मिन् श्लोके ज्योत्पत्ति अत्यधिकः प्रामाण्यः अत्यधिकः उत्तमः उपयोगी वर्तते उच्यते। एकस्मिन् वृत्ते चतुर्थांशे नवतिभागा नवत्यंशाः भवन्ति। तत्र यावज्जीवा अपेक्षिताः चापस्तु तावत् भागा विवादनीयाः। गणितज्ञैः तदाधारेण द्वि द्वि पञ्चकलात्मिका चापं कल्प्यते। इत्थमेव चतुर्विंशति ज्याधानि ज्याखण्डानि वा भवन्ति। तत्रैव कोटि उत्क्रमज्ञा कुजोत्क्रमज्ञा इत्यादयाः भवन्ति। अयो छात्राः, अस्य पाठस्य कानिचन पारिभाषिकपदानि सन्ति। तानि पारिभाषिकपदानि भवतां समक्षम् उपस्थाप्यन्ते। द्विज्या द्विज्यानां क्रान्तिचापं नवति अंशान्तरितं शिष्टा द्विज्या भवति। अर्थात् द्विज्या चापांशानां ज्या द्विज्या कथ्यते। उज्या उज्यानां अहोरात्रवृत्तिये लघुरूपं कुज्या भवति। ज्यानां मौर्वी सिञ्जिनी ज्या मौर्वी जीवा सिञ्जिनी इति नामभिः प्रसिद्धम्। उत्क्रमज्यानां ज्यान्तरे धनुरूपी उत्क्रमज्या भवति। अयि भो छात्राः, अस्तपाठस्य वृत्तचित्रं भवतां समक्षम् उपस्थाप्यते प्रदर्श्यते च। वृत्तं नाम तत्र
त्रिज्यानिर्मितं क्षेत्रं वृत्तं कथ्यते अस्य वृत्तस्य त्रया बिन्दवा महत्वपूर्णाः सन्ति प्रथमा त्रिज्या द्वितीयः जीवः तृतीया या विभागाः त्रिज्यानां वृत्तस्य केन्द्रात् परिधिपर्यन्तं त्रिज्या कथ्यते जीवानां ज्या उच्यते ज्या अर्थात् चापस्य एक प्रान्तात् चापस्य एक प्रान्तात् केन्द्रगामिनी रेखा द्वितीय प्रान्तात् केन्द्रगामिनी रेखो परिलम्बा तस्य चापस्य ज्या जीवा इति उच्यते तत्र वृत्ते चत्वारि पदानि भवन्ति तेषु प्रत्येकं पदे ज्यायाः विभागाः कृताः आचार्ये यथा मूलश्लोकः उच्यते इष्टां त्रिज्यां सा स्मृति दोर्भुजज्या कोटिज्या तदवर्गविशलेषमूलम् दोः कोट्यंसानां त्रमज्ये पृथक्ते त्रिज्या सृष्टे कोटिदूरोत्क्रमज्ये चापमध्ये खलुवाणरूपा स्यात्त्रिज्या त्रिविमोर्जिकायाः स्वर्गार्धमूलं सर्वेदभागजीव ततः कोटिगुणोऽपि तावान् त्रिविद्याकार्धं खगुणांश जीवा तत्कोटिजीवा खरसांशकानां क्रमोत्क्रमज्या प्रतियोगमूलात् दलं तदार्धं षट्सिञ्जिनी स्यात् त्रिज्योत्क्रमज्या निहितेर्दलस्य मूलं तदर्धान् षट्सिञ्जिनी वा तस्या पुनः तद्दलभागकानां कोटेश्च कोट्यंशदलस्य चैवम् एवं त्रिषट् सूर्य जनादि संख्या अरिष्ट जीवा सुधिया विधेया त्रिज्योत्ति वृत्ते भगणांकिते वा ग्राह्या अभिष्टा विगण्य जीवा अस्य श्लोकस्य अयम् आशयः आचार्यः प्रतिपादयति अत्र त्रिज्योति वृत्ते भगणांकिते वेत्थे तदन्ति वृत्त्यस्य उत्तरार्धं आदौ व्याख्यायते ज्योत्पत्तौ अभीष्टा त्रिज्या कल्पते कल्पते समायां भूमौ त्रिज्या मितांगुलेन सूत्रेण वृत्तं विलेख्य दिगंकितं कृत्वा तत्र एकस्मिन् वृत्त चतुर्थांशे नवति भागा भवन्ति ततो यवन् यावन्ति ज्यार्धानि कार्याणि तावद्वि विभागैः एकं वृत्त चतुर्थांशं निविद्य तत्र चिह्नानि कार्याणि तद्यथा तत्र चतुर्विंशति जीवाः साध्याः तत्र चतुर्विंशति भवन्ति एवं द्वितीय चतुर्थांशे ततो दिक्चिह्नात् उभयता चिह्नद्वयोपरि गतं सूत्रं ज्यारूपं भवति एवं चतुर्विंशति ज्या भवन्ति तासां ज्यानाम् अर्धानि ज्यार्धानि उच्यन्ते तत्प्रमाणानि अङ्गुलैः मत्वा ग्राह्याणि अथ आदितो व्याख्यायते एष्टा त्रिज्या स कर्णः कल्प्या या भुजज्या सा भुजा तयोः कर्णभुजयोः वर्णान्तरं पदं कोटिः भवति कोटीनां च कोटिचापस्य च कोटिज्या इत्यर्थः अर्थात् सम्पूर्णसम्मुखो भुजा कर्णः उच्यते सम्पूर्णसल्लोलो भुजौ भुजकोटिः भवतः कोटिचापस्य ज्या कोटिज्या उच्यते भुजचापस्य ज्या भुजज्या उच्यते तत्र ये भुजकोटिज्येते भुजकोट्यंसानां त्रिमज्ये ज्यातव्ये भुजज्या त्रिज्या तु यावद् विशोच्यते तावत् कोट्यंसानां उत्क्रमज्या विशिष्यते एवं कोटिज्या ऊना त्रिज्या भुजांसानाम् उत्क्रमज्या स्यात् अथ उत्क्रमज्या स्थानं दर्श्यते तत्र पूर्वलिखितवृत्ते चिह्नयोरुपरि गतं सूत्रं किल ज्या तदुपरि तयोः चिह्नयोर्मध्ये यद् वृत्तखण्डं तच्चापं धनुच्यते चापं नाम वृत्तस्य परदेहखण्डं चापमित्यभिधीयते वृत्ते वृत्तस्य परदेहखण्डं चापमित्यभिधीयते चापमध्यस्य ज्यामध्यस्य यदन्तरं वाणाकारं सा उत्क्रमज्ञा इति उच्यते त्रिभीमोर्मिकया इत्यग्रेसम्बन्धः साधारण्येन ज्याक्षेत्रं दर्शयित्वा अथ निर्दिष्टांशानां गणितेन ज्यानैनं त्रिभुमोर्मिकायाः
यदवर्गार्धस्य मूलं सा पञ्चचत्वारिंशत् अंशानां ज्ञा स्यात्। सा पञ्चचत्वारिंशत् अंशानां ज्ञा स्यात्। तस्य यावता कोटिज्या साध्यते तावत् तावत्येव भवति। यतः तत्र कोटेंशाः अपि पञ्चचत्वारिंशत् भवन्ति। अत्रोपत्तिः दीयते त्रिज्या भुजा त्रिज्या च कोटि तदवर्गयो पदं वृत्तान्तः संचतुरस्रस्य भुजा स्यात्। सैव नवतिभागानां ज्ञा तदर्थं ग्राह्यम् अतो वर्गयोगस्य चतुर्थांशः तथा। तदेव तत्र उच्यते त्रिज्या वर्गार्थम् अतः तन्मूलं सर्वे भागज्या इति उत्पन्नम्। अतः त्रिंशद् भागानां ज्ञा त्रिज्यार्थं कृता स्यात्। तस्या कोटिज्ञा षष्टिभागानां ज्ञा स्यात् इति। अत्रोत्पत्तिः पुनः दीयते वृत्तान्तापाति संसड्रस्य भुजो व्यासार्धमितः स्यादिति प्रसिद्धं गणिते दीयते। अतः त्रिज्यार्थं त्रिंशद् भागज्ञ इति उत्पन्नम्। अथ प्रावत् उत्क्रमज्ञ षष्टिभागज्ञा ऊना त्रिज्या राशेः उत्क्रमज्ञा सा कोटिरूपिणी भवति। क्रमज्ञा भुजरूपिणी भवति। तदत्रयोः निबद्धसूत्रं तत्करण तत्त्रिंशद्भागानां ज्ञारूपम्। अतः तदर्थं पञ्चदशभागानां ज्ञार्थम् इति उत्पन्नम्। एवं सर्वत्र तदेव तदा एव अर्धांशत्सिञ्जनीनाम् उत्पत्तिर्विधेयः। अथ प्रकारान्तरेण तदर्धांशत्सिञ्जनीम् आय त्रिज्या उत्क्रमज्या निहते दलस्य मूलं तदर्धांशत्सिञ्जनी स्यात् इति अस्य उत्पत्ते। तत्र आद्यक्षरचिह्नैः बीजप्रकारेण कथ्यते तत् उत्क्रमज्या ऊना त्रिज्या किल कोटिज्या। तस्या वर्गोऽयं तत्र वर्गोऽयं ऊ वा एकम् ऊत्री वा द्वि त्रि वा एकम् एकम् अनेन ऊना तृत्या कृति ऊर्जा कृति स्यात्। ऊ वा एकम् ऊत्रि वा द्वि अयं क्रमज्या वर्गम् उत्कृज्यावर्गितो जातः तदा ऊत्रि वा द्वि एक अस्य चतुर्भागः ऊत्रि वा एक एक अस्य मूलं प्रायम्। अतः उक्तं त्रिज्योत्क्रमज्ञा नेते दलस्य मूलं तदर्धांशत्सिञ्जनी स्यात् क्रमोत्क्रमज्ञा नेते दलस्य। एवं प्रकारेण तत्र वास्त्राचार्येण सिद्धां शिरोमणौ इदं पद्यम् उक्तं तथा च सरत्त्रिकोणमतौ अपि बलदेवमिश्रेण अयम् इषलोकः। एवं तस्याः अपि अन्या तदर्धांशत्सिञ्जनीति एवं कोटिज्यायाः अपि यावद्भि अभिमतं खण्डानि स्युः तद्दता यत् चतुर्विंशति खण्डानि तत्र राशेः ज्याष्टमं खण्डं तत् कोटिज्या इति उच्यते। कोटिज्या इति उच्यते षोडशं तत्र। तदनन्तरं च सर्वे भागज्ञा द्वादशं अस्मात् खण्डत्रयात् कथितप्रकारेण चतुर्विंशतिखण्डानि उत्पद्यन्ते। तस्मात् अष्टमात् तदर्धांशत्सिञ्जनी चतुर्थं तत् कोटिज्या विंशम् एवं चतुर्थात् द्वितीयं द्वाविंश च द्वितीयात् प्रथमं त्रयोविंश च एवं प्रथम एवं दशं चतुर्दश पद मेकोनविंशा सप्तं षट् दर्श दशैकादश त्रयोदशमिति अष्टमात् च दश चतुर्दश एकोनविंश सप्त सप्तदश एकादश त्रयोदश एक एवं च धीया। अथ द्वादशात् षष्टाष्ट दश त्रि एकादश विंश नव पञ्चदशानि अर्थात् षट् अष्टादश त्रि एकविंशति नव पञ्चदश त्रिज्या चतुर्विंशमितम् चतुर्विंशतिमिति गेयानि। अतः अविष्ट्याः ज्याः वा गेयाः। अतः अवशिष्टां योत्पत्तिः अग्रे वक्ष्यामः।
अत्र अग्रे द्या उत्पत्ति विषये उच्यते व्याख्या व्याख्या तत्र उपस्थाप्यते इष्टां त्रिज्यां सा श्रुति दो श्रुति दो उजज्या वृत्तस्य इष्टदज्यां करणं तथा द्या उजा भवति तत वर्ग विषये समूलं तस्य वर्गांतरस्य मूलं कोटिज्या भवति दोः कोट्यंसानां भुजकोट्योः अंसानां क्रमज्ये ये क्रमज्ये ते पृथक् त्रिज्ये शुद्धे कार्ये ते पृथक् पृथक् त्रिज्यातः विशोध्य कोटि दो उत्क्रमज्ये भवता भुजकोटित्योः उत्क्रमज्ये प्राप्येते ज्याचाप मध्ये ज्याचापयोः मध्ये वृत्ते खनुवाणरूपा उत्क्रमज्या स्यात् त्रिमौर्विकायाः त्रिज्यायाः वर्गार्धमूलं वर्गार्धस्य मूलं सर्वेदभागजीवा पञ्चचत्वारिंशत् अंशानाम् अर्थात् चत्वारि पञ्च अंशानां ज्या भवति सरार्थात् पञ्च वेदार्थात् चत्वारः भागार्थात् अंशा जीवार्थात् ज्या अर्थात् पञ्चचत्वारिंशत् अंशानां ज्या अयम् आशयः ततः कोटिगुणोऽपि तावन् कोटिज्यायाहमानम् अपि अर्थात् सरार्थात् पञ्च वेदार्थात् चत्वारः भागार्थात् अंशः जीवार्थात् ज्या तदैव कोटिज्यामानम् अपि पञ्चचत्वारिश अंशानाम् एव भवति त्रिवज्याकार्थम् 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 त्रिज्यार्थम् अर्थात् खा गुणांश जीव खम शून्यं गुणः त्रयः सत्व सत्व रजो तमो रूपाः गुणः त्रयः अनेन त्रि संख्या क्रियते अंशः अर्थात् अंशः जीव अर्थात् ज्या अर्थात् त्रिशत अंशानां ज्यामानं खा गुणांश जीवः त्रिशत अंशानां ज्यामानं भवति तत् कोटि जीव तस्य त्रिशत तस्य तेषां त्रिशत अंशानां कोटिज्या ग्राह्या खरसांशकानां खं शून्यं रस षड् अंश अंशकानां अर्थात् षष्ट्यंशानां ज्या भवति क्रमोत्क्रमज्या प्रतियोग मूलात् जलम् अर्थात् ज्या उत्क्रमज्योः वर्गस्य योगस्य मूलस्य अर्धं तदर्थांशक सिंजने अर्थात् तस्यापि अर्धज्या स्यादिति त्रिज्योत्क्रमज्या निहिते तदस्य मूलं त्रिज्यानां त्रिज्या उत्क्रमज्यानां उत्क्रमज्या निहतेः अर्थात् भागस्य तदस्य अर्थात् अर्धं मूलम् अर्थात् वर्गमूलं तदर्धांशक सिंजनी अर्थात् अर्धज्या भवते यदंशानाम् उत्क्रमज्या एवं त्रिषट् सूर्य जिनादि संख्या उक्तरीत्या त्रिषट् सूर्य जिनादया चतुर्विंशति ज्याः अर्थात् द्वि चत्वारि ज्यार्थं तत्र चत्वारि पञ्च अंशस्य एकं द्विज्या तदर्थम् अर्थात् द्वि द्वि अंश त्रिशून्यकला षष्टिः तदर्थेन एकेक शून्य एक पंच कलानां तृतीय संख्यायाः ज्ञानम् अविष्टज्यायाः श्रुतया विधेयाः अविष्टजीवायाः मानं गणकैः गणनीयाः त्रिज्योतिवृत्ते वर्णाङ्किते वा त्रिज्योत्पन्नवृत्ते चक्रांशि चक्रांश चक्रांश अङ्किते अर्थात् त्रिषट् शून्य अविष्ट जीवाः विगण ग्राहयाः अविष्ट जीवायामानि ज्ञातुं शक्यते।
अर्धव्याप्रेखे च रोमद्रसूत्रा त्रयक्षरचतुः जायते एन तेनो अर्धद्यावि ग्रहाणां कर्म सर्वम् इत्यादि श्लोके तत्र उक्तम् इत्यनेन अत्र अनुज्ययोः जीयोः अर्धत्वे अङ्गीकारात् वृत्तचतुर्थांशरूपार्धम् धनुषी व्यासार्धरूपा अर्धद्या भवति सा ये वृत्तस्य चतुर्थांशे त्रिराशीनां सत्त्वा मध्यमाक्ष रलोपेन त्रिज्या हेया सा केन्द्रात् अविता वर्तिपर्यन्तम् तन्मानविष्टम् स्यात् ततश्च मध्यसूत्रात् अविष्टपरिधिप्रदेश एकदेशपर्यन्तसूत्रम् अर्धज्या भुजज्या रूपा भुजः त्रिज्यः कर्णः इतरमध्यसूत्रात् तत्पर्यन्तम् अर्धज्या कोटिज्या तत्तुल्या पूर्वमध्यसूत्रभुजमूलपर्यन्तकेन्द्रात् कोटि कर्णभुजयो वर्णान्तरे इति तत्र प्रतिपादितम् कस्यांचित् समभूमौ अभीष्टाङ्गुलव्यासादरेखया वृत्तमेकं निर्माय तस्मिन् वृत्ते पूर्वापरबिन्दुं निश्चित्य त्रि षड् शून्य अंशाः कल्पनीयाः प्रत्येकस्मिन् अंशे च विकलाबिन्दवाः स्थापितव्याः इत्थं प्रकृतवृत्ते नवत्यंशात्मकाः चत्वारो भागाः भविष्यन्ति एकस्मिन् चतुर्थांशे चापि यावत्या जीवाः अपेक्षिताः तावत् तस्य विभाजनं करणीयम् तज्ञैः वृत्तस्य तन्मनसे चतुर्विंशतिविभागानां कल्पना तत्र कृता तस्मात् द्वि द्वि पञ्चकलात्मकं चापमानं प्राप्यते तच्च नव शून्य शून्य षष्टि षष्टिभिः गुणितः तदा चतुर्विंशतिभिः तत्र भगता भक्तः द्वि द्वि पञ्चकलात्मकं चापमानम् अर्थात् नव शून्य शून्य गुणिता षड् शून्य भक्तः द्वि चत्वारि तदा द्वि द्वि पञ्चकलात्मकं चापमानं प्राप्यते उत्कमध्यासरूपम् आय भास्कर तद्गता मध्यसूत्रात् उभयता तुल्यपरदेकदेशयोः संलग्न रिजिवीरेखा सम्पूर्णत्या भवति तत्सम्बद्धो अयम् परदि एकः देशः सम्पूर्णं चापि अनयोः मध्ये अन्तराले मध्यसूत्रान्तर्गता रेखा एकदेशा या रेखा बाणरूपा अवगता सा उत्क्रमत्या स्यादिति तस्याः योपत्ति इति परिवर्ति पूर्वमध्यसूत्रात् या भुजद्यः तत्तुल्यमे पूर्वकेन्द्रात् इतरमध्यसूत्रे कोटिद्यामूलपर्यन्तम् अन्तरं तदूनं व्यासादेन कोटिक्रमज्ञः स्यात् एवम् इतरमध्यसूत्रात् या कोटिद्यः तत्तुल्यमे पूर्वमध्यसूत्रे भुजद्यामूलपर्यन्तं तदूनात् त्रिज्या भुजोत्क्रमज्ञः स्यात् एवं ज्याक्षेत्रं प्रदर्शित्वा ज्यानयनं विनक्ति त्रिभुमोर्विकायाः यद्भागार्धस्य मूलं सा सर्वे यत्तिनेन पञ्चचत्वारिंशत् अंशानां ज्ञा स्यादिति अत्रपि शब्दः भुजकोट्योः तुल्यः इति अर्थः एवं गजाग्निवेदाग्निमितत्रिज्यानुरोधेन त्रिज्या वर्गः एकम् एकम् अष्ट एक नव अष्ट चत्वारि चत्वारि अस्याः अर्थं पञ्च नव शून्य नव नव द्वि द्वि दशमलव दशमलव एकम् अस्य सूक्ष्मं मूलं पञ्चचत्वारिंशत् अंशानां या अर्थात् द्वि चत्वारि त्रि एक एक पञ्च नव इयं च तत्र प्राप्यते स्पष्टाधिकारोक्तः चतुर्विंशतिध्यासु द्वादशी भवति अथ त्रिज्यार्धे त्रिंशत् भागानां ध्या स्यात् त्रिंशत् भागानां कोटिजीव षष्टिभागानां ध्या स्यात् यदा त्रिज्या त्रि चत्वारि त्रि अष्ट अर्धम् एक एक राशिध्या एक सप्त एक नव अष्टमी प्रकृतेः अस्याः वर्गा द्वि नव पञ्च
चत्वारि नव षड् एक त्रिज्या वर्गा सूत्याः तदा अष्ट अष्ट षड् चत्वारि अष्ट अष्ट त्रि त्रीणि अष्ट मूलम् द्विराशि षोडशी अर्थात् द्वि नव सप्त सप्त द्वि त्रि चत्वारि त्रि इति प्राप्यते। क्रमोत्क्रमध्या इति एषाम् अंशानां क्रमध्या ज्ञाता तेषाम् अंशानां उक्तरीत्या उत्क्रमध्या कोटिध्या मूनां त्रिज्या रूपा ज्ञेया। ततः तयोः क्रमध्ययोः वर्गयोः एक्यात् मूलस्य अर्थं ज्ञेयम्। ज्ञात् क्रमध्या उत्क्रमध्या सम्बन्धिभागानाम् अर्धांशाः तेषाम् क्रमध्या स्यात् इत्यर्थः। त्रिज्यावितव्यासार्थेन यद् वृत्तं तद् द्वादश राशिकं कार्यं तत्र परिधौ तद् व्यासार्थेन वृत्तं ज्ञेयम् इति। तद् वृत्त पूर्व पूर्ववृत्त सम्पातात् तद् व्यासार्थेन पुनर्वृत्तं ज्ञेयम्। पुनः तद् पूर्वपरिधि सम्पातात् तद् व्यासार्थेन वृत्तम्। एवं पूर्ववृत्ते षड् वृत्तानि भवन्ति, तेषु व्यासार्थं त्रिज्या सा पूर्ववृत्ते षडस्त्र भुजरूपा राशिद्वयस्य सम्पूर्णज्या तदर्धमेक राशे अर्धज्या स्यादिति। अतः तथा च चाहे श्रीपति श्रीपतिना उक्तम् क्षेत्रे षडस्त्रे हृदयाख्यरज्जो बाहो समागोल वदन कोल विदो वदन्ते वृत्ते परिणाय षडंश जीवा निष्कम्भ खंडे समोपलब्धे। अर्थात क्षेत्रे षडस्त्रे हृदयाख्यरज्जो बाहो समा गोल विदो वदन्ते वृत्ते परिणाय षडंश जीवा निष्कम्भ खंडे समोपलब्धे। अस्य श्लोकस्य अयम् आशयः आचार्यः प्रतिपादयति। श्रीपति त्रिज्या उत्क्रमज्या क्रमज्ञा खाता अर्धस्य मूलं यदंशानां उत्क्रमज्ञा स्यात् तदंशार्धानां क्रमज्ञा स्यात् इति तच्चाय त्रिज्योत्क्रमज्ञी इति। अत्र पद्ये वा इति प्रकारान्तरं सूच्यते। पञ्चचत्वारिंशत् भागानाम् उत्क्रमज्ञा एक शून्य शून्य सप्त त्रिज्या गुणा त्रि चत्वारि षड् द्वि शून्य षड् षट् अर्धिता एक सप्त त्रि एक शून्य त्रि त्रि अस्याः मूलं सार्ध द्वाविंशति अंशानां ज्ञा। अर्थात् एक त्रि एक पञ्च तत्र भक्तः एक नव एक अथ एव एक राशिक्रमज्ञाः चत्वारि षट् एक त्रिज्या गुणिताः त्रिज्या गुणाकार्या एक पञ्च अष्ट चत्वारि नव एक अर्धं सप्त नव द्वि चत्वारि पञ्च नव मूलं पञ्चदश भागानां ज्ञा। अर्थात् अष्ट नव शून्य इदं प्राप्यते। एवं षड् जीवाः सिद्धाः तस्मात् आह तस्याः इति जीवायाः सकाशात् पुनरेवं उक्तरीत्या तद्दर्भागकानां तत्सम्बन्धि अंशार्धांशानां ज्ञा ततोऽपि तदं तद् अर्धांशानां ज्ञा इति पुनः पुनः इति यावत् इष्टज्या सिद्धि भवेत्। कोट्यंशज्यायाः सकाशात् उक्तरीत्या कोट्यंशार्धानां ज्ञा ततोऽपि तदर्थांशानां ज्ञा इति पञ्चभागानां ज्ञा इति कोटिज्यः स्यात्। विंशतितमा तद् उन्त्रिज्ञा पञ्चदश भागानाम् उत्क्रमज्ञा स्यात् तस्याः सकाशात् त्रिजोत्क्रमज्ञा नेते दलस्य मूलं तदर्थांशिञ्जिनीषात् यदि तत्र उत्पन्नं सार्धसप्तभागानां द्वितीया स्यात् एवं तस्याः कोटिज्यायाः सार्धद्वयशीति भागानां स्यात् प्रकृतेः द्वाविंशति द्वाविंशीत्या स्यात् तदुनत्रिज्या सार्धसप्तभागानाम् उत्क्रमज्या प्रकृतेः द्वितीया इति स्यात् अस्याप्तरीत्या पादचतुस्सहस्राणां ज्या प्रकृतेः प्रथमा इति स्यात्। तत्कोटिज्या सपाद षट् सी सदा सपाद षट् सीत्यंशानां प्रवृत्तेः त्रयोविंशि स्यात् तद् ऊनत्रिज्या प्रकृतेः प्रथमा उत्क्रमज्ञा स्यात् तथा उक्तरीत्या अपेक्षया सार्धसप्तकलेन भागद्वयस्य अपेक्षया स्यात् ततोऽपि उक्तरीत्या सपाद षट् पञ्चाशत् कलानां ज्ञा
इति स्यात्। एवं च गणकेन अविष्टांशानां ज्ञा विधेया साधनीया इति भावः। स्वच्छेयः यन्विताद्या इष्टाः तत्संख्येया नवत्यंशाः ताः कलाः वा वक्ताः यल्लब्धं तदन्तरेण अविष्टा ज्ञा उक्तरीत्या साधनीया। तेन अर्धांशज्ञा प्रकारेण तदन्तराभावेन यत्र ज्ञा सिद्ध्यति सा उपेक्षणीया। यत्र च तदन्तरेणोक्तप्रकारेण ज्ञा सिद्धिः स्यात् तत्र पूर्वापरज्ञाभ्याम् अनुपातेन ज्ञा साध्या इति सूचितम्। यथा अत्र ग्रन्थे चतुर्विंशतिजीवाकल्पनेन त्रिषट् सूर्यजिनादयः अर्थात् चतुर्विंशतिजीवा उक्तरीत्या उत्पन्ना। पञ्चचत्वारिंशत् अंशानां ज्ञा अर्धज्ञा साधनरीत्या षष्टि तृतीया जीवा भवति न अन्या। एवं प्रकारेण तत्र कोटिज्यायाः उपजीवत्वात् सर्वं तत्र साधितम्। एवं प्रकारेण अष्टादश अंशानां नवमी अष्टादशांशानां ज्ञागमन असम्भवात् अनुपातस्य अत्र असङ्गत्वात् प्रकारान्तरेण सूक्ष्म प्रकारेण च ज्ञानं कृतम्। त्रिज्योतवृत्ति इति तत्र सर्वं प्रतिपादितम्। त्रिज्यावृतव्यासार्थेन कृतवृत्ते द्वादशराशिकला विकलादि अङ्किते अभीष्टा जीवा विगण ग्राह्या इति। एवम् अभीष्ट अंशानां सूक्ष्मजा एवं प्रकारेण सर्वं साधितम्। अस्य पाठस्य सारांशरूपेण वयं वक्तुं शक्नुमः। यथा वस्त्रम् ऊर्ध्वादक्रमेण तन्तुभिः एव निर्मितं भवति तथैव गोलेऽपि ज्याभिः एव निर्मितं भवति। अतः गोलज्ञानाय आदौ ज्याज्ञानं परम् आवश्यकं भवति। तस्मात् कारणात् ज्यासाधनोत्पत्ति देया ज्योत्पत्ति साधनीया। तत्र भास्कराचार्येणापि उक्तम् अर्धज्याग्रे खेचरे मद्दसूत्रात् त्र्यक्सरिसतो जायते येन तेन। तदनन्तरञ्च वृत्तस्य इष्टत्रिज्या करणः ज्या भुजा वर्गान्तरमूलं कोटिज्या भवति। तत्र सम्पूर्णसम्मुखो भुजा करणः कथ्यते सम्पूर्णसंलग्नौ भुजौ भुजकोटि भवतः। अर्थात् जीवा कोट्यंशानां क्रमज्ञा भवति। चापस्य एक प्रान्तात् केन्द्रगामिनी रेखा द्वितीये प्रान्तात् केन्द्रगामिनी रेखोपरि लम्बा तस्य चापस्य ज्या उच्यते। एवं ज्यावसात् तत् कोटिज्यापि भोज्यापि साध्यते। ज्याचाप मध्ये बाणरूपा उत्क्रमज्ञा भवति। अयं पाठः भवद्भिः समीचीनतया तत्र अधीतः पठितः ज्ञातः स्यात्। अस्य पाठस्य विषये भवन्तः समीचीनतया ज्ञातवन्तः इत्युक्त्वा विरमामि। जयतु संस्कृतं, जयतु भारतम्।